कोदंडम शिशरंबुजेल भुजगेन्द्र भोगपशापकन्वामेन क्षुरिकां विपक्षतलने पक्षेण दक्षेण च कांत्या निर्जित नीरद पुरभित क्रीडन गिरादाकृते पुत्रोऽस्माकमनल्प निर्मलयसा निर्मातु शर्मानिजम् प्रत्यद्दिव्रात वक्षस्थल रुदिर सुरापान भक्तम रुषट्कम चापे तंदाय दिष्टं हृदय सरसिजे तापहंता पिंचोत्तम से सरण्य पशुपति तनयो नीरताप प्रसन्नो देव पायात अपायात चमर बपुषो सावधान सदानः आकेटा जपने चरस्य गिरिजा सक्त सुसंभो सुतः स्त्रादुंजो भुवनं पुरा समय निख्यात किरादाकृतिम् कोदंड चुरीगात रोगन ऋजे पिंजावतम सोज्वल तत्व मामव सर्वदा रिपुगणात्रस्तं दया वारिदे यो मां पीडयति प्रसख्य सततं देहे त्वदेकाश्रयौ भित्वा तस्य रिपोरुरश्चुरिगयशादाग्रय दुर्मदे देवा त्वत्करपङ्कजोल्लसितय श्रीमङ्गिरादाकृते त्वत्प्राणान्वितरान्तगाया च वपुः कालारिपुत्राञ्जसा विद्यो बर्म सुदर्वचो विरसताम् सन्तप्तशल्योपमैः धृत्तानाम् द्विशतम् अशान्तमनसङ्किल्लोऽस्मि यावल्पृशम् तावत्त्वम् चुरिका शरासनसिते ममाविर्भवन् स्वामिन् देवकिरातरूपसमयव्रजद्विवर्गम् क्षणात् हत्तुम् वित्तम दुर्मता ममरता चोरास्त ये दुर्जनाः स्तेषाम् मर्म सुधाणया सविसिकैस्तुत्कार्मुकाणि सुश्रुतैः शास्तारम् द्विशतम् किरातवपुषम् सर्वार्थतन्त्वामृते पश्याम् यत्र पुरारिपुत्र शरणन्नान्यम् प्रपन्नोऽस्म्यहम् यक्षप्रेतपिशाच भूतनिवह दुःखप्रदाभीषणा भादान्तेन रसोणितो सुखदयो यो मान् विप्रेरितः चापज्यानि नानि ददैत्रैः स सकलान् संमृज्य दुष्टग्रहान् गौरीशात्मज दैवदेश्वर किरादाकार संरक्ष माम् द्रोक्तुम् ये निरतास्त्वदीय पदपद्मैकान्त भक्ता च मे मायाश्चन्यकलेवराश्च विशदानाद्यै सदा कर्मभिः वस्यस्तम्बनमारणादिकुशल प्रारम्भ दक्षानरीन् दुष्टान् संवर देव देव सवराकार त्रिलोकेश्वर तन्वावा मनसा गिरा त्वत्पाद प्रणदस्य मे निरपरावतस्यापि ये मानवः सर्वान् संवरदान् गिरीश सुतापत्र योगानपि त्वामेकम् च वराकृते भयहरुन्नादम् प्रपन्नोऽस्म्यहम् कष्टम् राजवणैः सदा परिभूतोऽहम् कलैर्वाजभिश्चान्यार्गोरतरैर्मग्नोऽस्मि दुःखातुरः हा हा किम् कर वै विभो शबरवेषम् त्वामभीष्टार्थतम् वन्देऽहम् कुरु कृपाम् आर्तस्य बन्धो मयि स्तोत्रम् यः प्रजपेत् प्रशान्तकरणैर्नित्यम् गिरादाष्टकम् सक्षिप्रम् वसगान् करोति रुपतिसापद्धवैरानपि हत्वा चात्मविरोधिनः खलु जनान् दुष्टग्रहानप्यसौ यात्यन्तयमधूतभेतिरगितो दिव्याङ्गतिम् शाश्वतिम् किरातमूर्तये श्रमणमय्यप्प इति श्री किरातास्तक स्तुतिः सरी देरु ओ चित निराशा ओ सारी नाम।